सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन सन्न्यासी राज्ञा तस्मै सुवर्णमयं भिक्षापात्रं दत्तं। सन्न्यासी तेन भिक्षायाचनं करोति स्म। कश्चन चोरः तत् सुवर्णमयं भिक्षापात्रं चोरणीयम् इति निश्चित्य तं सन्न्यासिनं रहसि अनुसृतवान्। एतद् ज्ञातवान् सन्न्यासी भिक्षापात्रं कुटीरात् बहिः अक्षिपत्। तस्य प्राप्त्या चोरस्य सन्तोषः जातः, किन्तु अनन्तरक्षणे चिन्तनम् आगतम्। निर्व्यामोहम् अमूल्यं भिक्षापात्रं बहिः क्षिप्तवान् अयं महात्मा एव इति। अतः सः अन्तः गत्वा तं सन्न्यासिनं नमस्कृत्य स्वस्य चौर्यवृत्तिमपि निवेद्य अपृच्छत्, अमूल्यं वस्तु निर्व्यामोहं कथं क्षिप्तं भवता इति। मम दृष्ट्या तत्तु भिक्षापात्रमेव। तस्य प्राप्त्या भवतः प्रयोजनं किमपि भवेत् इति विचिन्त्य मया बहिः क्षिप्तम् इति अवदत् सन्न्यासी। क्षणं विचिन्त्य चोरः अपृच्छत्, महात्मा भवान्, भवादृशतां प्राप्तुं कति जन्मानि अपेक्षेरन्? एतस्मिन् एव जन्मनि तादृशः स्तरः प्राप्तुं शक्यः भवता अपि। अहं तु वृत्त्या चोरः, चोरवृत्तिम् अहं त्यक्तुं न अर्हामि। एवं स्थिते मया भवदुक्तः स्तरः कथं प्राप्तुं शक्यः? श्वासोच्छ्वासविषये अवधानं भवतु, ततः चित्तशुद्धिः प्राप्यते। चौर्यसमये अपि उच्छ्वास-निश्वासयोः विषये अवधानं भवेत्। चोरः ततः निर्गतः। चौर्यसमये अपि उच्छ्वासनिश्वासयोः विषये एव अवधानं भवति स्म इत्यतः तेन चौर्यं कर्तुमपि न शक्तम्। अल्पे एव काले सुवर्णधनादयः शिलामृत्तिकादयः इव अभासन्त। सः सन्न्यासिनं दृष्ट्वा स्वस्य अनुभवं श्रावयित्वा अपृच्छत्, आर्या, इदानीं मया किं करणीयम् इति। यदि धनसुवर्णादिकम् एव इच्छसि तर्हि चौर्यवृत्तिम् एव अनुवर्तय इति अवदत् सन्न्यासी। नैव, अहं सुवर्णधनादिकं तुच्छं मन्ये। अहं भवतः शिष्यत्वं प्राप्तुम् इच्छामि, अतः तद् अङ्गीकृत्य अहम् अनुग्रहणीयः इति वदन् चोरः तं सन्न्यासिनं नमस्कृतवान्। तस्मिन् एव दिने सः तस्य सन्न्यासिनः शिष्यः जातः। गच्छता कालेन आत्मशुद्धिं प्राप्य सः उत्तमं जीवनम् अयापयत्।